ध्रुवाय नमः। ध्रुवं मावायामि ध्रुवाय त्रागच। ॐ ध्रुवाय आश्रपाश्रपाद्यर्घ्य गन्धपुष्पदपदिमाखमर्यत्ति दुर्वापदराखितपुष्पाणि स्वाहा वौषट्। ॐ चित्रदेवानामुद्गातमेकं चक्षुमित्रस्य वरुणस्य अग्ने आप्राद्या वा पृथिवी अन्तरिक्ष सूर्यमात्मजगतमस्तस्तु सच्च। ॐ परिधासें औषधि सरस्वती फुल ସରସ୍ୱତୀରେ କଳସରେ ଦିଅ। ଏଇ ପଣ୍ଡିତ ତଳେ ଯାଅ, ମୋର ପଳେଇ ନା କଳସରେ ଟିକେ ଟିକେ ପକ ତଳେ ଦେଇ ଜଳ ଯାକ ଆଉ କଳସରେ ପକ। ଓମ୍ ଯା ଔଷଧି ପୂର୍ବଜାତା ଦେବେଭ୍ୟಂ ତ୍ରିଯୁଗಂ ପୁରା ମନେନୋ ବୃଣାବହಂ ଶତଧାମାनि ସପ୍ତ ଚ। ଓମ୍ ହିରଣ୍ୟଗର୍ଭ ସମବର୍ତ୍ତତାଗ୍ରେ ଭୂତସ୍ୟ ଜାତଂ ପତିରେକ ଆସୀत् सदाधरं पृथिविद्यामृते मां कस्मै देवायं हविषा विधेम। ॐ परिधासे जसदासे दीर्घायुत्वाय जरदष्टिरश्मि शतं च जीवामि शरदः सुवर्चरायुष्मे समभिसंवैष्ये। ॐ यज्ञोपवीतं परमपवीतं बृहस्पतेज स्यहजं पुरस्तात् आयुष्यमग्रं प्रतिमोच शुभ्रं यज्ञोपवीतं बलमस्तु तेज। ॐ यशस्या देवा पृथिवी यशसेन्द्रा बृहस्पति यशो भगश्च मा विद्या यशो मां प्रतिपद्यताम्। ॐ श्रियश्च ते लक्ष्मीश्च पत्ना अहोरात्रि पार्श्वनक्षत्राणि रूपमस्न व्यातम् ଆରେ ସିନ୍ଦୁର ଟିକେ କଳସରେ ସବୁ ଲଗେଇଛ। ଓମ୍ ଉଦିତାରୁଣ ସକାଶಂ ଜବା କୁସୁମ ସନ୍ନିଭಂ ସୀମନ୍ତ ଭୂଷଣାର୍ଥାୟ ସିନ୍ଦୁରଂ ପ୍ରତିଗୃହ୍ୟତା। ଓମ୍ ଶ୍ରୀଖଣ୍ଡ ଚନ୍ଦନମ ଦିବ୍ୟ ଗନ୍ଧାଢ୍ୟମ ସୁମନୋହର ବିଲେପନମ ସୁର ଶ୍ରେଷ୍ଠ ଚନ୍ଦନମ ପ୍ରତିଗୃହ୍ୟତା। ଓମ୍ କାଣ୍ଡାତ୍ କାଣ୍ଡାତ୍ ପରୋହନ୍ତି ପୁରୁଷା ପୁରୁଷୋସ୍ପରି ଏବାନୁ ଦୁର୍ବିପତନୁ ସହସ୍ରେଣ ସତେନ ଚ। ନମସ୍କାର କର। ଓମ୍ କଳସସ୍ୟ ମୁଖେ ରୁଦ୍ର କଣ୍ଠେ ବିଷ୍ଣୁ ପ୍ରକୀର୍ତ୍ତିତମ୍ ଅଧେଶ୍ଚୈବ ସ୍ଥିतो ବ୍ରହ୍ମା ମଧ୍ୟମାତୃଗଣା ସ୍ମୃତା କୁଖो च ସାଗରା ସ୍ଥିତम् ସପ୍ତଦୀପା ଚ ମେଦିନୀ।